द्वितीयस्कन्धः अथ 30ोऽध्यायः 30th chapter from श्लोका 1. कपिल उवाच तस्यैतस्य जनो नूनम् नायं वेदोरुविक्रमम् पाल्यमानोऽपि बलिनः वायोरिव घनावलिः यं यम् अर्थमुपादत्ते दुःखेन सुखहेतवे तं तं धुनोति भगवान् पुमान् शोचति यत्कृते यद् अध्रुवस्य देहस्य यद् अध्रुवस्य देहस्य यद् अध्रुवस्य देहस्य अनुबन्धस्य दुर्मतिः ध्रुवानि मन्यते मोहात् क्षेत्रवसूनि च जन्तुर्वैभव एतस्मिन् यां यां योनिमनुव्रजेत तस्यां तस्यां स लभते निर्वृतिं न विरच्यते नरकस्थोऽपि देहं वै न त्यक्तुमिच्छति नारत्या निर्वृतौ सत्याम् देहमाया विमोहितः आत्मजाया सुतागार पशुद्रविण बन्धुषु निरूढमूलहृदय आत्मानं बहुमन्यते
सन्दह्यमान सर्वाङ्ग तेषामुद्वहनाधिना करोति अविरतं मूढः दुरितानि दुराशयः आक्षिप्त आत्मेन्द्रियस्त्रीणाम् असतीनां च मायया रहोरचितया लापैः सुषुम्नां कलभाषिना गृहेषु कूटधर्मेषु दुःखतन्त्रेषु अतन्त्रितः कुर्वन् दुःखप्रतीकारम् सुखवन्मन्यते गृही कुर्वन् दुःखप्रतीकारम् सुखवन्मन्यते गृही अर्धैरापादितैर्गुर्व्या हिंसयेतस्ततश्च तान् उष्णाति येषां पोषेण शेषभुग्याद्यधः स्वयम् वार्तायां लुप्यमानायाम् आरब्धायां पुनः पुनः लोभाभिभूतो निस्तत्वः परार्थे कुरुते स्पृहा कुटुम्बभरणकल्पः कुटुम्बभरणकल्पः
वृथोद्यमः श्रिया विहीनकृपणः ध्यायन् श्वसिति मूढधीः एवं स्वभरणाकल्पम् तत्कलत्रादयस्तथा नाद्रियन्ते यथा पूर्वम् हीनाशा इव गोचरम् तत्रापि अजातनिर्वेदः म्रियमाणः स्वयं वृथैः जरयोपातवैरूप्यः हरणाभिमुखो गृहे एवमत्योपन्यस्तम् गृहपाल इवाहरण्य आमया व्यप्रदीप्ताग्निः अल्पाहारोऽल्पचेष्टितः आमया व्यप्रदीप्ताग्निः अल्पाहारो अल्पचेष्टितः वायुनोत्क्रमतोत्तारः तपसमृद्धनाडिकः श्वासकृतायासः कंठे घुरघुरायते शयानः परिशोचद्भिः परिवीतस्वबन्धुभिः वाच्यमानोऽपि न ब्रूते कालपाशवशं गतः
भरणे व्यापृतात्मा जितेन्द्रियः क्रियते रुदतां स्वानाम् वेदनयास्तधीः यमदूतौ तदा प्राप्तौ भीमो सरभसे क्षणौ तदृष्ट्वा नस्तहृदयः सकृन्मूत्रं विमुञ्चति यातना देह आवृत्य आशैर्बद्ध्वा गले बलात् नयतो दीर्घमध्वानम् दण्ड्यं राजभटा यथा तयोर्निर्भिन्न हृदयः तर्जने जातवे पतुः पतिष्वभिर्भक्ष्यमाण आर्तोघं स्वम् अनुस्मरन् चित्रत्वरीतो अर्कदवानलानिलैः सन्तप्यमानः पतितप्तवालुके वृक्षेण पृष्ठे कषया च ताडितः चलत्य शक्तोऽपि निराश्रमोदके तत्र पतन् श्रान्तः मूर्छितः पुनरुत्थितः तथा पापीयसानीतः तमसा यमसादनम्
योजनानां सहस्राणि नवतिं नवचाध्वनः त्रिमुहूर्तैर्द्वाभ्यां वा नीतः प्राप्नोति यातनाः आदीपनं स्वगात्राणाम् वेष्टयित्वा उल्मुखादिभिः आत्ममांसादनं क्वापि प्रकृतं परतोऽपि वा तच्चन्द्राभ्युद्धारः स्वगृद्रयमसादने सर्पवृश्चिकदंशाद्यैः दशद्विश्चात्मवैशसम् चिन्तनं चावयवशो प्रजादिभ्योऽभिदापनम् पातनं गिरिशृङ्गेभ्यः नोदनं शाम्बुगर्तयोः यास्तानिस्रान्धतानिस्रा गौरवाध्याश्च यातनाः कुन्ते नरो वा नारी वा वितस्सङ्गेन निर्मिताः अत्रैव नरकस्वर्ग इति वादः प्रचक्षते या यातना वै नारक
वैनारिभ्यः ता इहापि उपलक्षिताः एवं कुटुम्बं बिभ्राण निदरम्भर एव वा विसृज्येहो भयं प्रेत्य भुङ्क्ते तत्फलमीदृशम् एकः प्रपद्यते ध्वान्तम् कृत्वेदं स्वकलेवरम् कुशलेतरपाथेयः भूतद्रोहेण यद्भृतम् दैवेनासादितं तस्य कमलं निरये पुमान् भुङ्क्ते कुटुम्बपोषस्य कृतवित्त इवातुरः केवलेन हि अधर्मेण कुटुम्बभरणोत्सुकः याति जीवोऽन्धथा मिश्रम् चरमं तमसः पदम् केवलेन हि अधर्मेण मदस्तान्नरलोकस्य यावतीर्यातनादयः क्रमशस्तमनुक्रम्य पुनरत्राव्रजेत् शुचिः